अर्यमाणं वरुणगो सोममश्विना सरस्वतीना शुभगामयस्करता तन्नो भातो मायो तवस्तो मे भूवातु वेखजन्माता तत्पिता द्यौः तदग्रबाणः सोमसुतो मायो भुवतदशवेन विनोतं कृष्णायूयं कमीशानन् जगतस्पतिर्नाहो माये वयं मोहानो जेता सदमिर्विदे आसन्नप्रायुगो रक्षितारो दिवे दिवे स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु दीर्घदस्वामरुतः ऋषिमातरः सुवञ्जावानो विदधे भुजगमयः अग्निजिह्वामनवः शूरचक्षुषो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षभिर्यजत्राः धीरैरङ्गैः वागोतस्तनु देवासे मयि देवायितं यदायुः सातामिन्नु शरदो अन्तिदेवा यत्रा नश्चक्रा जरसन्तानो नाम पुत्रासो यत्र पितरो भवन्ति मानो मद्व्यारिरिखतायुर्गन्तोः आदित्रिजौ आदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमदितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोहृदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगो शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः असित तन्नो अवयं कुरु सन्नः कुरु प्रजाभ्यो वयन्नः पशुभ्यः गणानान्त्वा गणपतिगो हवामहे प्रियाणान्त्वा प्रियपतिगो हवामहे निधीनान्त्वा निधिपतिगो हवामहे वस मम आमजानि गर्भधोम तोमजासि गर्भध्वम् अम्बे अम्बिकें बालिके न मानयति कश्चनः शोकः सुभद्रिकाङ्कां पिल्लवासिनीं नमः संभवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च
इदं विष्णु विचक्रमे त्रेधा निददे पदं समूलमस्य पागो सुरेश्वाहा कृष्णेन रजसा प्रथमानो निवेशयन् मृतन्मर्तञ्जैरण्येन सविता रथेन देवो याति भुवनानि पश्यन् ॐ श्रीमन्महागणाधिपतये नमः सोमकाश्चैकदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि यपदे शृणुयारमे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटेश्चैव विघ्नतस्य न जायते शुक्लं वरदरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वरदं ध्याये सर्वविघ्नोपशान्तये अभीष्टार्थसिद्धार्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनो हरि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपतेश्चन्द्रियुगा स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजय बिन्दिवरश्यामो हृदयस्थो जनार्दन यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धर तत्र श्रीविजयरवो तिरेतुर्मानि तिरेमतिरे मम अनन्या चिन्तयन्तो मां योजना परिपाससि तेषां नित्ययुक्तानां योगाचेऽहं पाम्यं स्मृति सकलकल्याणं भाजनं यत्र जायते पुरुषं दवजं नित्यं व्रजामि शरणं हरि सर्वेषारम्भकार्येषु तपस्ते भुवनेश्वर देवादिसन्तो सिद्धिं परमेशान्तो जनार्दन विश्वेशां माधवं तुण्यं दण्डपाणि च भैरवं वन्दे काशीकुवं गङ्गा भवानी मणिकर्णिका वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं कुरु भानु ब्रह्मा विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये इष्टकामार्थसिद्धये स्वस्ति श्रीमन्महागणाधिपतये नमः। ल अब त्यो एउटा फल चलाइ